अस्तु, नमो नमः। अद्य नमो नमः। 57 प्रसङ्गः शनिवासरस्य आ, कृष्णपक्षचतुर्थी इति अहं स्वीकरोमि। प्रातःकाले तृतीया आसीत्, परन्तु अधुना तु चतुर्थी आरम्भम् अभवत्। अग्रे गच्छामः। अद्य मालती-महोदय प्रायशः आगन्तुं न शक्नोति, अतः शब्दस्य उपयोगं कुरु, वयं क्रीडामः, चित्रस्य वर्णनं कुरु, नमिता महोदय कथायाः रचनं कुरु। महोदय अस्ति खलु? आमाम्। क्रीडामः। तदनन्तरं समयः अस्ति चेत् मार्जालस्य मुखं दृष्टं नाम रूपकाणि ये ये सन्ति ते स्वीकृत्वा वयं पठामः। कोऽपि आगतः? ओ, मालती महोदय आगतवती। नमो नमः मालती महोदय। नमो नमः। कथमस्ति भवती? भवत्याः सम्यक् सम्यक् अस्ति। पित्रा न अस्मि। पितृ पितृ पित्रोः पित्रोः स्वास्थ्यं कथमस्ति? पित्रोः वा? पितृ समीचीनम् अस्ति। पितृ ऋकारान्त कोऽपि वदतु। पिता पितॄणां Pituhu is father's. पितुः पितुः। स्वास्थ्यं सम्यक् अस्ति वा? समीचीनम् अस्ति। अस्तु महोदय। अस्तु, अग्रे गच्छामः। ओहोहो, एकनिमिषम्। दृश्यते वा? दृश्यते। अधुना न न दृश्यते। न न। पुनः अहं करोमि। हम्म, एकम्। एकनिमिषं, क्षम्यताम्। अधुना दृश्यते वा? आम्। अस्तु, एवमेव करोमि। चित्रस्य वर्णनं कुरु, चित्रं चिनोतु, तस्य उपरि त्रीणि वाक्यानि रचयतु। अस्तु। कः प्रथमं गन्तुम् इच्छति? तृतीयचित्रं नवविधभक्ति उपरि अस्ति। किम् अभवत्? श्रूयते वा? Amam shruyate. Aham vadami va. वदतु महोदय। अड्वर्टैस्मेण्ट् आङ्ग्लभाषायां यद् वयं वदामः, संस्कृते प्रायशः विज्ञापन अथवा प्ररोचन इति वक्तुं शक्यते।
द्वितीयचित्रं वास्तविकतया विज्ञापन अथवा प्ररोचन अस्ति। अस्तु। आम्, अहं तृतीयचित्रं स्वीकरोमि। अस्तु। भवानेव उक्तवान् तत् नवविधभक्ति अस्ति इति। अहं तत्र एव प्रथमवाक्यं न स्वीकरोमि। आम्, अहं तत्र एव सर्वे लिखन् अपि अस्ति। किन्तु प्रथमे श्रवण वा? इति चिन्तयामि। मालती महोदय, प्रथमश्रवण एव खलु? आम्, अस्तु, प्रथमे श्रवण एव इति अहमपि मन्ये। आम्, तत्र एव सर्वं लिखम् अपि अस्ति। श्रवण, कीर्तन, अनन्तरं स्मरण, अनन्तरं पादसेवन, अर्चना, वन्दना, दास्य, सख्य, अनन्तरम् आत्मनिवेदन। किन्तु नवविध भक्तिमध्ये आत्मनिवेदन सर्वस्य उपरि अपि श्रेष्ठः इति अस्ति। आत्मनिवेदन सम्पूर्ण समर्पणं करणीयं तत् मध्ये। भगवन्तः प्रति एव सम्पूर्णं समर्पणं यत् करोति तदेव आत्मनिवेदन इति वदन्ति। सख्या इस् सख्या भगवान् सखः समानम् इति चिन्तनं यत् करोति तदेव सख्या इति। दास्य भगवन्तः किं मालिकः, अहं दासः, तत् समानं भक्ति अस्ति। एतत् सर्वे कथं भक्ति करणीयं, सम्यक् महोदय। फार्म् आफ् वर्शिपिङ्ग् तावदेव। मध्ये सीतादेव्याः चित्रमपि अस्ति अस्मिन् चित्रे। तावदेव। धन्योऽस्मि काव्य महोदय। अग्रे कः? न, अग्रे का? सर्वे स्त्री एव अत्र। नमिता महोदय। अहं द्वितीयचित्रं स्वीकरोमि। एतत् विज्ञापनम् अस्ति। श्रीरङ्गं रेलस्थानं दृश्यते। रेलस्थानेन बहिः किम् अस्ति तत् दृश्यते। श्रीरङ्गं देवस्थानं दृश्यते। जनाः सन्ति। एकं ग्रामम् अस्ति। जनाः देवालयस्य अन्ते गच्छन्ति। एका नारी अस्ति। सा अन्यजनानां कृते आह्वानं करोति। आह्वानं करोति। अस्तु, धन्योऽस्मि नमिता महोदय। अनघा महोदय। प्रथमचित्रे एका देवी अस्ति। सा दुर्गा देवी अस्ति वा? सरस्वती। राजस्थान सरस्वती एव वा? राजस्थान किम् अस्ति, मिनियेचर् पेण्टिङ्ग् अस्ति खलु, लघु चित्राणि तत्र रचयित सरस्वती देवी। ओ अस्तु। प्रथमचित्रे सरस्वती देव्याः चित्रणम् अस्ति। सा एका तत् बकपक्षी अस्ति वा? आम्, बकपक्षी उपरि उपविष्टति। तथा तस्य हस्ते एकत्र वाण्ड् इत्युक्ते किम्? वाण्ड् न, तद् लेखनी इति अहं चिन्तयामि। लेखनी एव वा तत् वाण्ड्? वोल्डेमॉर्ट् वाण्ड् समाने अस्ति तत्। क्षम्यताम्। आम्,
तस्य मुखे अपि बहु तस्य एक्स्प्रेशन् कथं वदनीयं सेरीन् एक्स्प्रेशन् अस्ति आनन्ददायक न आनन्दमय आनन्दमयी अस्ति सा तस्य विद्या तथा तस्य बुद्धि तस्य मुखे एव इट् इस् showing प्रदर्शयति in her face yes प्रदर्शते प्राज्वलित हाँ, प्राज्वल्यम् प्रज्वलितमस्ति आम् प्रज्वलितमस्ति। तावदेव हाँ एक हस्ते कमण्डलमपि अस्ति मैन्युस्क्रिप्ट् इत्युक्ते यू कैन से तालपत्रं तो तालपत्रम् अस्ति द्वितीय हस्ते लेखनी What was the connection between यस महोदय न श्रूयते महोदय अहं द्वितीयचित्रं चिनोमि रेलयानं यस्य अड्वर्टैस्मेण्ट् विज्ञापनम् अस्ति एकः महिला अस्ति महिला नववारी शाटिका मध्ये अस्ति श्रीरङ्गं मन्दिरे श्रीरङ्गनाथस्वामी मूलदेवता अस्ति पुरातनमन्दिरम् अस्ति then what else actually I'll tell in English actually this the Ramanujam vigraham in the temple is actually living he's alive like it's sort of like embalming so you can see the eyes it's actually real and they apply kesar and all that on the vigraham Ramanujasya vigraham is it like a samadhi? It's like the samadhi and on the samadhi they have applied or what is not no it's not samadhi he is alive like even now you can see the eyes Jeevitam and eva iti not manya what do you say iti कथ्यन्ते कथ्यन्ते धन्यवादः धन्योऽस्मि महोदय अग्रे गच्छामः सीमा महोदय उक्तवती सा न वदति इति मौनव्रतं स्वीकरोति सा अतः अग्रे गच्छामः बहु शान्ता अस्मि अतः नमितायाः निमित्ता किं कारणेन मौनव्रतं धारयति मायापुर गत्वा आगतवती अतः प्रायशः मायापुर कोलकाता जगन्नाथपुरी कथमस्ति सीमा महोदयस्य मौनव्रतं भग्नः भवति यदि अहं तूष्णीं तिष्ठुं शक्नोमि वा न वा पश्यामि पश्यामः अस्तु नमिता महोदय ओके I will start अहं मम स्क्रीन् शेर् करोमि दृश्यते वा ओके 1 सेकेण्ड् इदानीं बिग् स्क्रीन् ओके बृहत् दृश्यते सो एकमेकं
Varam. Okay, 1 second. One by one, you can all tell, हम्म, or whoever wants to tell, you can tell. Like you have to describe what you see and build a story. अर्थात् अहं एकवाक्यम् उक्त्वा अन्यजनान् अवसरः लैक् Dadatu. Yeah. दानीयं वा अथवा यद् यदि अहं त्रीणि वाक्यानि वक्तुम् इच्छामि चेत् तदपि कर्तुं शक्नोमि वा? Huh. How many ever sentences you can? You can tell for one picture. Then next picture, next person. ओ ओके ओके एकम् एव अस्ति। Okay. Yeah. आरम्भं कुर्मः। चित्रस्य उपरि का वदिष्यति यत् We can say यूयं सर्वे एकैकं क्रमेण वदतु. Yeah. Shall I call out the names? आम् तथैव करोतु। Okay. See. Okay. काव्य भगिनी. आम् अस्मिन् चित्रे एकः राजः अस्ति तथा तस्य द्वौ पत्न्यौ अपि स्तः एकः सुरुचिः एकः सुनीतिः Oh, you already know. नास्ति अहं गेस् कृतवती केवलम् Oh, yeah. So ध्रुवस्य कथा एव वा yeah. Spoiler alert. You shouldn't have said it. न काव्यमहोदय सर्वं जानाति खलु? नास्ति अहं प्रथमे चिन्तितवती अन्तर्यामी अस्ति अन्तर्यामी नास्ति अहं तु प्रथमे चिन्तितवती रामस्य कथा वा इति किन्तु तत्र केवलं द्वौ राण्यौ वा केवलं वा केवलं नास्ति केवलं द्वौ नास्ति द्वौ आम् नास्ति तत्समाने न उक्तवती दशरथः त्रीणि पत्न्याः सन्ति खलु तत्कारणात् अहम् एतत् प्रायशः ध्रुवस्य कथा इति चिन्तितवती Still प्रयत्नं कुर्वन्तु अवश्यम् Okay. So okay, काव्य भगिनी भवती उक्तवती किम् उक्तवती? आम् द्वौ पत्न्यौ स्तः एका सुनीति एका सुरुचि ओके अग्रे गच्छामः अनघा भगिनी राजः अस्ति तस्य द्वौ पत्न्यौ अपि स्तः बालकौ स्तः ते द्वौ अपि क्रीडन्तौ स्तः सर्वे हसन्मुखी सन्ति क्षम्यताम् ओके नेक्स्ट वरुण महोदय हरितवर्ण शाटिका सुरुचि वा अथवा सुनीति वा ओके एक्चुअली शी इज सुनीति ओके व्हेन आई फॉरगॉट सुनीति अहं विस्मृतवती सुनीति ध्रुवस्य माता ओ सुनीति ध्रुवस्य माता वा Yeah. So it should be Suruchi. Actually, she enjoyed the king's attention. So it should be Suruchi. अस्तु वदतु सुरुच्याः पुत्रस्य नाम अहं न जानामि काव्यमहोदय वदतु अहमपि विस्मृतवती कोऽपि ऊतः प्रारम्भं भवति उत्तमः ओके सुरुच्याः पुत्रस्य नाम उत्तमः सुरुचि ध्रुवस्य सर्वप्रिय पत्नी अपि राजमाता वा वक्तुं शक्यते वा न राजमाता न
सर्वप्रियपत्नी आसीत्। अत्र उत्तमः मार्जालस्य कृते क्रीड न सर्वे क्रीडति वा न उत्तमः एव क्रीडति खलु हा सो उत्तमः मार्जालस्य कृते क्रीडति क्रीडति ओके मार्जालस्य कृते न मार्जालेन सह क्रीडति तृतीय विभक्ति मार्जालं सह क्रीडति सह तृतीय विभक्ति अपि उपयोगं कर्तुं शक्यते खलु महोदय but it's like through the cat with the cat, no? मार्जालेन सह I have to check it. मार्जालेन सह अपि वक्तुं शक्यते इति अहं चिन्तयामि अस्तु अग्रे गच्छामः अग्रे गच्छामः मालती महोदय ए ध्रुव अस्ति वा ध्रुव ध्रुवः माता ध्रुवस्य माता he is telling ध्रुव वदति अहं पिताया नो पितुः Pitu. No, on the. I want to sit on the lap of my father. So. That will come next. Actually, you have to tell, like that will come further ahead. Okay, now what is he doing? Yeah. I think here you have to talk about the jealousy. Yeah. Matsaryam. Yes. Matsarah. Oh. Suruchi eva harita varna shatika खलु? तद् वक्तव्यं महोदय सुरुचि मुखे क्रोधः अस्ति बहु she is very jealous means what is jealousy मात्सर्यं खलु मात्सर्यं मुखे मात्सर्यं दृश्यते ईर्ष्या ते दीपस्य समान अस्ति दृष्टि फुल ऑफ फायर ओके अग्रे गच्छामः सीमा महोदय भवती वदति वा प्रयत्नं करोमि ओके AI कृत्रिम बुद्ध्या निर्मितं चित्रं सुन्दरम् अस्ति धन्यवादः शाटिके सुन्दराः सन्ति द्वौ राज्ञौ सुन्दरौ स्तः the word for queen is ragni एकः अपरस्य ईर्ष्या करोति तर्जनं करोति बालस्य मुखे भीतिः अस्ति भीतिः नास्ति बालस्य मुखे दृश्यते खलु चिन्ता अस्ति सा सुरुचि सुनीत्याः कृते किं वदति तत् वदतु डैलाग् अपि वदतु महोदय डैलाग् वार्ता भवती पिङ्गलवर्णस्य शाटिका सम्यक्तया न धृतवती सम्यक् नास्ति खलु this jealousy is beyond like saree and jewelry and all that केवलं मम पुत्र एव राज्ञस्य समीपं गन्तुं शक्नोति न तु भवत्याः पुत्रं let me just check if it is going in order or not just 1 second अहं किञ्चित् चित्राणि मिस्
चिन्ता मास्तु महोदय, काव्य अस्ति खलु, काव्य वदति यत् नास्ति तत्र सा कथा वदति। Okay, just 1 second. I'll have to rename the file. Give me like 2 minutes. Just 2 minutes. 2 निमिषौ एव वयं ददामः। Please. Yeah. इदानीं सम्यक् अस्ति, क्षम्यताम्। अहं चाट् मध्ये पितृ शब्दस्य विभक्तिरूपं प्रेषयामि, एकनिमिषम्। एतत् चित्रम् अभवत् खलु। नेक्स्ट् चित्रं। नौ इट् इस् करेक्ट्। प्लीस् टेल्। या का वदति? सीमा महोदय। हेलो। एकनिमिषः। ओके ओके। I forgot the word for lap. Lap, wait, we did it last week. Jangha. Uruhu api vaktum shakyate. Uruhu is chest. No. Urubangam iti naam asti khalu bhasasya natakam. Urubangam is thigh. Urukaha is also short. Utsangaha. Ankaha, Utsangaha. Okay, anyways. बालकः ध्रुवः राज्ञस्य अङ्गे स उपविशति, क्रीडा करोति। राज्ञः तस्य पुत्रस्य कृते बहु प्रेमः प्रदर्शयति। द्वौ बालकौ सम्यक्तया क्रीडितौ। ध्रुवा अपि इच्छां प्रकटं करोति। अहमपि भवतः ऊर्व उपरि उपविश्यम् इच्छामि इति। ओके, अग्रे गच्छामः। काव्य भगिनी। वरुण महोदयः उक्तवान् वा? काव्य महोदय किमर्थम्? अहम् उक्तवान् इति चिन्तयामि। अस्तु। आम्, अस्तु। अनन्तरं एतत् सर्वं श्रुत्वा सुरुचिः आगच्छति। सुरुचिः ध्रुवस्य प्रति वदति, त्वं राजस्य वा? किं क्षम्यताम्? राजा विभक्ति एकनिमिषम् अहं प्रेषयामि। राज्ञस्य ऊरोः उपरि त्वं मा उपविश, तत् केवलं मम पुत्रस्य अधिकारमस्ति इति ध्रुवस्य प्रति निन्दनं करोति। उत्तमम्, अग्रे गच्छामः। इदानीं तु अनघा भगिनी भवती वदतु। एतत् विषयं यदा ध्रुवः तस्य माताया सह समीपे गत्वा वदति, तदा तस्य माता सुनीति तथा सुरुचि मध्ये कोलाहलं भवति। ओके, सो सुरुचि वदति भवती गच्छतु, राजभवनात् गच्छतु इति वदति। वरुण महोदय। अतः सुनीति अन्य ग्रामं गच्छति स्वस्य
बालकं प्रासादं त्यक्त्वा हा? स्वस्य प्रासादं त्यक्त्वा, having left her तस्य palace, प्रासादं she त्यक्त्वा अन्यग्रामं गच्छति, तस्याः पुत्रम् अपि नयति। ओके, सम्यक्। हा, मालती महोदय। Shamyatam, I don't know what to say. We will help you, Mode. Yeah. So he goes to meditate right now. Is that the thing? No, I think one more step before that. What is that? So he's asking why I can't sit on my father's lap, is it? No. माता कथमहं मम पित्रः जाङ्घा I put the उपरि Vibhakti, Mode. I put the Vibhakti in the group. It's open in front of me. Sir, Krishnasya upari, something you have to say. You have to involve let's Krishna. first listen to Seema Mode. I'll Prathamam come to it. Seema Mode Okay. Kim. I'll come to it. माता कथमहं पितरी जङ्घा उपरि पितरी सप्तमी विभक्ति पितरी जङ्घा उपरि उपविष्टुं न शक्नोमि, अहं किमपि सम्यक् कार्यं न कृतवान् वा? एवं श्रुत्वा तस्य माता बहु शान्त्या वदति, तत्तु न बालकः, भवान् बहु उत्तमं बालकम् अस्ति। चित्रस्य Nama dosha asti va? Does she say that it is my fault? न No, okay. एवं सर्वं भगवान् श्रीकृष्ण दृष्टवान्। चित्रस्य पृष्ठभागे अपि तस्य विग्रह द्रष्टुं शक्यते। भगवान् सर्वं दृश्यन्ति, कथं किं करणीयं सर्वं जानन्ति। ओके, अग्रे गच्छामः। So you have already described this picture also, I think. Like, he cries and he tells, Saha vadat uktavan, kimartham pita mahyam mama krute na kridati iti. Agre gacchamaha. Kavya bhagini bhavati vadati va? आम् किं वदनीयम्, ते प्रार्थनां कुर्वन्ति कृष्णस्य प्रति। अनन्तरं ओके, अनघा भगिनी। सुनीति वदति ध्रुवस्य समीपे, यदा तुभ्यं किमपि उत्तराणि आवश्यकं चेत् कृष्णस्य प्रति एव पृच्छतु इति। आम् सत्यम्। ओके, वरुण महोदय। ध्रुव वने गत्वा नारायण इति आह्वानं करोति वा, अथवा अन्य Narada asti. Anmani. Narada is coming, I think, no? सः नारायण इति श्रुतवान् वा वने? न सः वदति, सः एव वदति, उच्चारणं करोति। सः जपं करोति नारायण इति। किमर्थं इत्युक्ते तस्य माता उक्तवती खलु, यत् किञ्चित् अपि प्रश्नः अस्ति चेत् नारायणस्य प्रति करोतु इति, अतः। ओके, सम्यक्। मालती महोदय। नारायण श्रुत्वा
नारद आश्चर्यचकितं भवतः मम who is saying Narayana Narayana just like me? That's what he thinks. And he comes there. अपि च सः किं वदति ध्रुवस्य कृते भवान् गृहं प्रत्यागच्छतु इति वदति. वदति ध्रुवा सीमा महोदय. ओम नमो भगवते वासुदेवाय. ध्रुवस्य जपं श्रुत्वा तत्र देवर्षि नारदः आगतवान्. ओम नमो भगवते वासुदेवाय इति श्रुत्वा सः तत्र आगतवान्. सः पूर्वमेव आगतवान् महोदय. आगत्वा देवर्षि नारायण जपं कृतवान्. ओम नमो भगवते वासुदेवाय इति मन्त्रं शिक्षयति. ओके. ओ मन्त्रं शिक्षयति वा? ओम नमो भगवते वासुदेवाय. अग्रे गच्छामः. काव्य भगिनी. आम्, नारद महर्षिः ध्रुवस्य प्रति तत् मन्त्रं पाठयित्वा एतत् उपरि जपं करोतु इति वदति. अनन्तरं ध्रुवः तत् जपं प्रारम्भमपि करोति. ओके. अनघा भगिनी. ध्रुवः जपं मन्त्रदीक्षा स्वीकृत्वानन्तरे वृक्षासने घोरतपः प्रारम्भयति. सम्यक्. वरुण महोदय. किञ्चित् कालानन्तरं वा अहं न जानामि. किञ्चित् कालानन्तरं तत्र श्रीकृष्ण एव प्रकटयति. सः आश्चर्यचकितः अभवत्. साक्षात् कृष्ण एव. Krishna, actually it is Vishnu. Oh, okay. But in AI I was getting only Krishna. Limitations अस्ति. अस्तु विष्णु. अहं तस्मिन् अनन्तरम् अहं वास्तविकतया कथा किम् इति अहं पुनः पठामि. भगवान् विष्णुः बालकस्य तपस्या जपं दृष्ट्वा उक्तवन्तः वा? because out of respect is God, no? That's why. उक्तवन्तः. ओके. अग्रे गच्छामः. मालती महोदय. हेलो. ध्रुवः goes to the palace. Palace is what? भवनं अथवा राजभवनं. गच्छति अपि शासनं करोति. परन्तु अत्र तु ध्रुवः नक्षत्र इति not नक्षत्र. He goes back to the palace and then he starts ruling. And then in the end वरं ददाति. वरं दत्तवान् विष्णु भगवान् ध्रुवस्य कृते वरं दत्तवान्. किं वरं? उत्तर दिशि उत्तरदिशि ध्रुवः तारा अभवत्. आम्. अस्तु, धन्यवादः.
धन्योऽस्मि पितुः नमिता अङ्के महोदय। ध्रुवः स्थातुं न शक्तवान्, अपि च सः जगतः पितुः पादयोः उपविष्टुं शक्नोति स्म। आम्, आम्। सम्यक् महोदय। अस्तु, अस्तु अग्रे गच्छामः। धन्योऽस्मि नमिता महोदय। धन्यवादः। शब्दस्य उपयोगं कुरु। शब्द अस्ति आक्रोशम्। त्रीणि वाक्यानि रचयित्वा अन्यजनान् अवसरं समर्पयतु। यथा उदाहरणम्, आक्रोशनं कः करोति, अहं न इति आक्रोशयति। अग्रेशन् खलु। आक्रोशम् अथवा तस्य रूपम् उपयोगं कृत्वा वाक्यानि। आक्रोशं दुर्गुणम् अस्ति, सदा प्रथमवाक्यं शान्तम् every time you should be peaceful. शान्तस्वभावं स्वीकरणीयम्। अस्तु, स्वीकरणीयम्। प्रथमवाक्यम्। अस्तु, द्वितीय। यदा आक्रोशम् अस्ति दर्शयति आक्रमयति तदा कार्यं न भविष्यति। Work will not get done, no? अस्तु, कार्यं न भविष्यति। मालती महोदय, का अस्ति तत्र? My sister-in-law, Mama Bhagini. नमस्ते महोदय, नमस्ते। नमस्ते। विजयलक्ष्मी। नमस्ते। नमस्ते। हाँ, तदपि द्वितीयवाक्यं महोदय, कार्यं न भविष्यति। अभवत्। आक्रोशम् एक राक्षसगुण अस्ति। अस्तु, क्रीडा अग्रे कः? अग्रे का? प्लेयर् आक्रोशं दर्शयन्ति। के महोदय? प्लेयर्स् क्रीडाक्षेत्रे क्रीडाकारः आक्रोशं दर्शयन्ति, प्रदर्शयन्ति। अस्तु महोदय, सम्यक्। कारणेन विजयम् अभवत्। अस्तु, काव्या महोदय, अनघा महोदय। कोऽपि अनघां भवती अवकरिका इति वदति चेदपि सः कदापि आक्रोशं न दर्शयति। सा बहु सन्तुष्टा भवति। अनघा महोदय, भवत्याः स्वभावं तत् असत्यम्। भवती आक्रोशं दर्शयति वा? अहं सन्तोषी न भवामि, आक्रोशं न दर्शयामि, किन्तु अहं सन्तोषं कदापि न भवामि। अवकारिका अन्नगास्य कापिरैट् अस्ति। लक्षणं, परन्तु अहं न वदामि। अहम् इच्छामि अनघा महोदय अग्रिमशनिवासरे अपि आगच्छति इति, अतः आगच्छति। काव्या मह्यम् आक्रोशेन ताडयति। नास्ति, मह्यम् आक्रोशमेव न आगच्छति। आम्, अहं योगा शान्तं गदाधर भीम। अहं सर्वदा शान्तरूपेण एव भवामि। अहं योगा छात्रा अस्मि, तत् कारणात्। योगाभ्यासस्य
आक्रोशनं कः करोति? सर्वे। तर्हि दूरदर्शनवार्ता वादविवादे अतिशयेन आक्रोशं वर्तते। युद्धे आक्रोशम् आवश्यकं भवति। आक्रोशकजनैः सह वयं शिष्टाः भवितुं न शक्नुमः। तावदेव। अस्तु महोदय। अहं वदामि। महिलायाः क्रिकेट् वर्ल्ड् कप् मध्ये महिलाः आक्रोशनं दर्शितवत्यः। अस्तु। अहं प्रयासं करोमि। यदि अहं गास्यामि चेत् तत् आक्रोशम् एव इति भासते। आक्रोशनं कृत्वा किमपि न लभ्यते। अस्तु। यदा यदा अन्यायं भवति तदा तदा आक्रोशनम् भवति। आवश्यकमस्ति। नव्य भगवद्गीता प्रवचनम्। अस्तु। अध्यापकः वर्गे आगत्य उक्तवान्, आक्रोशनं कृतवान्, किमर्थं कोलाहलम् इति। तावदेव वा? अग्रे गच्छामः वा? अस्तु। अधुना मार्जालस्य मुखं दृष्टं वयं पात्राणि स्वीकृत्य पठामः। एकनिमिषम्। दृश्यते खलु? दृश्यते वा? आमाम्। अस्तु। वयं कुत्र स्थगितवन्तः? जन्मना अन्धोऽस्मि, मूर्ख वै। No, this is also over. अभवन्। हाँ, माया दर्पणः। अस्तु। अत्र महर्षि उत्तरा श्रीकृष्णः पाण्डवाः युधिष्ठिर बहु जनाः आवश्यकम्। अस्तु। उत्तरा का स्वीकर्तुम् इच्छति पात्रम्? सीमा महोदय, भवती महर्षि स्वीकरोतु। अस्तु। उत्तरा? काव्या महोदय? अहं श्रीकृष्णः स्वीकरोमि। अस्तु अस्तु, सम्यक्। अनगा महोदय, उत्तरा? क्षम्यताम्, अहं श्रोतुं न शक्तवती। मालती महोदय? न। तर्हि नमिता महोदय शक्यते वा? मालती महोदय? न, मोबैल् मध्ये। अस्तु अस्तु। नमिता महोदय, भवती उत्तरा स्वीकरोति किम्? अहं पाण्डवाः स्वीकरोमि। अहं सूत्रकार शब्दानि अपि वदामि। राजभवनं, महर्षिः, पीठे,
उपविष्टवान् अस्ति। अभिमन्योः पत्नी उत्तरा तस्य महर्षेः नमस्कारं कुर्वती अस्ति। उत्तरे भवत्या कृतेन अतिथिसत्कारेण अहं नितरां सन्तुष्टः अस्मि। किमपि वरं याचतु। महर्षे, भवतः अनुग्रहः एव वरः। पुनः किम् अन्यत् याचामि? वत्से, सन्तुष्टोऽस्मि तव अनेन उत्तरेण। तथापि मम सन्तोषार्थं किमपि दातुम् इच्छामि। स्वीकरोतु एतत् उपायनम्। कन्थातः दर्पणं स्वीकृत्य तस्यै ददाति। महर्षे, किम् एतत्? एषः कश्चन दर्पणः, किन्तु एषः साधारणः दर्पणः न, अपि तु अतिविशिष्टः दर्पणः। किम् एतस्य वैशिष्ट्यं महर्षे? एतस्य वैशिष्ट्यम् एतदस्ति यत् यदि भवती अत्र पश्यति तर्हि यः भवती सर्वदा स्मरति तस्य मुखमेव दृश्यते, न तु भवत्याः मुखम्। एवं वा? आम्, भवतु। अहं साधयामि। शुभमस्तु। आशीर्वादं करोति। अनुगृहीतास्मि। नमस्करोति महर्षिः गच्छति। स्वगतम्। अहो, कियान् सुन्दरः अस्ति एषः दर्पणः। अस्तु, एतस्य परीक्षां करोमि। मुखस्य पुरतः गृहीत्वा पश्यति। अहो, एतत् मम पत्युः अभिमन्योः मुखम्। तन्नाम सः सर्वदा मामेव स्मरति। अतः अत्र तस्य मुखं दृश्यते। अहो, महान् सन्तोषः। श्रीकृष्ण। श्रीकृष्णः प्रविश्य उत्तरे किं कुर्वती अस्ति? आगच्छतु भगवान्, पश्यतु, अत्र एकः दर्पणः अस्ति। दर्शयति। कुतः प्राप्तः एषः दर्पणः? अस्माकं राजभवनं प्रति यः यतिवरः आगतः आसीत् सः एतं दत्तवान्। अस्य महत् वैशिष्ट्यम् अस्ति। किं तत् वैशिष्ट्यम्? अत्र यदि पश्यामः तर्हि यः अस्मान् सर्वदा स्मरति तस्य मुखं दृश्यते। एवं वा? तर्हि निश्चयेनापि विशिष्टः अस्ति एषः दर्पणः। सत्यमेव। पाण्डवाः प्रविशन्ति। श्रीकृष्णः दृष्ट्वा, अहो, सर्वेपि पाण्डवाः समागताः। प्रविश्य, भगवन् नमो नमः। शुभमस्तु। युधिष्ठिर उत्तरां दृष्ट्वा, उत्तरे भवत्याः हस्ते किम् अस्ति? आर्य, एषः दर्पणः अस्ति। पश्यन्तु भवन्तः। सर्वेभ्यः दर्शयति। अस्य दर्पणस्य महत् वैशिष्ट्यम् अस्ति। अर्जुनः, किं तत् वैशिष्ट्यम्? यदि यत्र पश्यामः तर्हि यः सर्वदा अस्मान् स्मरति तस्य मुखमेव दृश्यते। भीमः, अहो, तर्हि निश्चयेनापि अयं विशिष्टः दर्पणः। अस्य परीक्षां कुर्मः किम्? कुतो न, अवश्यं कुर्मः। अहमेव अस्य परीक्षां करोमि। उत्तरे दर्पणं ददातु। उत्तर ददाति। इदानीम् अहम् अत्र पश्यामि। द्रष्टुम् उद्युक्तः भवति। युधिष्ठिरः स्वगतम्। अहो, कृष्णः पश्यति। अहं चिन्तयामि निश्चयेन तत्र मम मुखमेव दृश्यते, यतः अहं सर्वदा कृष्णमेव स्मरामि। अर्जुनः, अहमेव पठामि वा सर्वं? स्वगतम्। अहं चिन्तयामि तत्र निश्चयेनापि मम एव मुखं दृश्यते, यतः अहं खलु कृष्णम् अहोरात्रं स्मरामि। भीमः, निश्चयेन तत्र मम मुखमेव दृश्यते, यतः अहं सर्वदापि मनसा कृष्णमेव स्मरामि। As usual, everyone forgot Nakul Sahadev. युधिष्ठिरः, भगवान् किमर्थं विलम्बः? पश्यतु,
हा श्रीकृष्णः पश्यामि पश्यति मुखे आश्चर्यं च प्रकटयति युधिष्ठिरः मम मुखं दृष्टं खलु सोरि किम मम मुखं द्रष्टुं किं कृष्णः न इति शिरश्चालनेन दर्शयति भीमः मम मुखं द्रष्टुं किं कृष्णः पुनरपि न इति शिरश्चालनेन दर्शयति अर्जुनः गर्वेण मम खलु मुखं दृष्टम् श्रीकृष्ण न हि भवत्सु कस्यापि मुखं न दृश्यते अपि तु शकुनेः मुखं दृश्यते युधिष्ठिर अहो आश्चर्यं भीम भगवान् कथम् एतत् शक्यम् अत्र आश्चर्यं किमपि नास्ति शकुनिः मां सर्वदा स्मरति इत्येतत् सत्यमेव अतः तस्य मुखम् अत्र दृश्यते अर्जुनः केशव तत् कथम् शकुनिः प्रतिक्षणमपि कृष्णं कथं मारयेयम् इत्येव चिन्तयन् भवति अहोरात्रं तस्य सा एक एव चिन्ता अतः सः एव माम् अत्यधिकं स्मरति तस्य मुखम् अत्र दृश्यते इत्येतत् उचितमेव अस्ति सर्वे अहो आश्चर्यम् अस्तु अत्रैव स्थापयामः अग्रिमशनिवासरे मार्जालस्य मुखं वयं पठामः अस्तु अग्रिमशनिवासरे पुनर्मिलामः शुभरात्रि राम राम सीमा महोदय धन्योऽस्मि भवती तस्याः मौनव्रतं भग्नं कृत्वा अद्य उक्तवती धन्योऽस्मि धन्यवादः शुभरात्रि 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 राम राम शुभरात्रिः राम राम शुभरात्रिः